దేవీ నవరాత్రుల్లో దుర్గాదేవి మనకి తొమ్మిదవ రోజు ఆఖరి రోజున సిద్ధిదాత్రీ దేవిగా దర్శనమిస్తుంది ఆ అమ్మని ఈ ధ్యాన శ్లోకాలతో మనం ఆరాధిస్తే అమ్మ అనుగ్రహం మనకు లభిస్తుంది రండి ధ్యాన శ్లోకాలని మనం అందరం కలిసి పారాయణ చేద్దాం ఓం దేవి చేద్దాంధర్వ యక్ష असुरैरमरैरपि सेव्यमानसदा भूयात् सिद्धिदासिद्धिदायिनी या देवी सर्वभूतेषु मा सिद्धिधातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितमनोरथार्थं चन्द्रार्धकृतशेखरं कमलास्थितां चतुर्भुजां सिद्धिदात्री यशस्विनीं स्वर्णवर्णनिर्वाणचक्रस्थितां नवमदुर्गात्रिनेत्रं शङ्खचक्रगदा पद्मधरां सिद्धिदात्री भजेऽहं पीतां मृदुहास्य नानालङ्कारभूषितम् मञ्जीरहारकेयूरा किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दनापल्लवाधरां कान्तकपोला पीनपयोधरां कमनीयां कञ्जनाभां शङ्खचक्रगदा पद्मधरामुकुटोज्वलां स्मेरुमुखी शिवपत्नीं सिद्धिधात्री नमोस्तु ते पीताम्बरपरिधानां नानालङ्कारभूषितां नलिनस्थितां नलिनाक्षी सिद्धिधात्री नमोऽस्तु ते परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परमभक्ति सिद्धिदात्री नमोऽस्तु ते विश्वकर्त्री विश्वभर्त्री विश्वहर्त्री विश्वप्रीतां विश्ववाञ्चिता विश्वातीतां सिद्धिदात्री नमोऽस्तु ते भुक्तिमुक्तिकारिणी भक्तकष्टनिवारिणी भवसागरतारिणी सिद्धिदात्री नमोस्तु ते धर्मार्धकामप्रदायिनीं महामोहाविनाशिनी मोक्षदायिनी सिद्धिदात्री वृद्धिदात्री नमोऽस्तु ते इति श्रीसिद्धिधात्रीस्तोत्रम्